अस्य श्री उत्तरचरित्रस्य रुद्रसीमा सरस्वती देवतानुष्टुप्छन्दः भीमाशक्ति भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ॐ ध्यानम् घण्टाशूलहलानि शङ्खमुसुले चक्रं धनुसायकाम् हस्ताब्जैर्दतिं गणान्तविलसच्चितां सुतुल्याप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतं पूर्वामत्र सरस्वतीमनुभजे सोमवादिदैत्यार्दिनी। ॐ क्लीं विष्णुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचेतते ते लोक्यं यज्ञभागस्य हृता मद्बलाश्रया तावेव श्रूयतां तद्वधिकारं तथेन्दवम् को वीरमतयाम्यं चाक्रते वरुणस्य च तायैव पवनारिद्धिं चक्रत्रुवैनिकर्म च ततो देवा विनिर्धुरता वृष्टिराज पराजिता रताधिकारस्त्रिदशहस्ताभ्यां सर्वे निराकृता महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयस्माकं वरो दत्तो यथा पश्मताखिला भवतां नाशिष्यामि तत्क्षणात् परमं पदम् इति कृत्वा मतिं देवामिमवन्तं नगेश्वरं जुगमुस्तत्र ततो देवी विष्णुमायं प्रतुष्टो देवावुचुः नमो देवे महादेव्ये शिवाय शततं नमः प्रकृतिभद्राय नियता प्रणता स्मताम् रौद्राय नमो नित्याय गौरे धात्रे नमो नमः ज्योत्स्नाय चिद्रूपण्ये सुखाय शततं नमः कल्याणे प्रणतां वृद्धे श्रद्धे गुरो नमो नमः नैरत्ये भूवृतां लक्ष्मी सर्वाणे ते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारण्ये ख्याते तथैव कृष्णाय धूम्राय शततं नमः अति सौम्यातिरौद्राय नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय दिव्यकृते नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संवृता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्येत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्व
भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सत्त्वं तस्यै व्याप्तिदेवे नमो नमः। चित्तीरूपेण या कृष्णन्मेतद्व्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरे पूर्वमभीष्टशांश्रिया तथा सुरेन्द्रेण धीरेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदा। या सम्प्रतं चोत्ततदैत्यतापिते रश्माभिः सा च सुरेर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति न सर्वपदो भक्तिविनम्रमूर्तिभिर्षिरोवाच। एवं स्तवदियुक्तानां देवानां तत्र पार्वती स्नातु अभयया तोया जानभ्या निर्गनन्दनम्। साव्रवीतांसुरां शुभ्रोर्भवद्भिस्तूयते शरीरोतश्चास्याः सम्भूता वृक्षिवा। स्तोत्रममेतत्क्रियेत् शुम्भदैत्यानिराकृते देवे समिते समरे निशुम्भेन पराजिते। शरीरे कोशादत्तस्या प्रवत्या निःसृताम्बिका कौशिकेति समस्तेषु तथा लोकेषु गीयते। तस्यां विनिर्गतायं तु कृष्णा भूतसा पार्वती कालिकेति समाख्याता हिमाचलकृता श्रिया। ततो अम्बिकां परां रूपां विभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृतो सुमनिशुम्भयो। ताभ्यां शुम्भाय चाख्याता देव सुमनोहरा काव्यस्तत्र स्त्रीमहाराजो भाषन्ति हिमाचलम्। नैव तादृक् क्वचित् रूपं दृष्टां केनचिदुत्तमं ज्ञायतां काव्यसो देवी गृह्यतां चासुरेश्वर। स्त्रीरत्नमती चाङ्गी धोत्यन्ती दितिस्तिषा सा तु तिष्ठति दैतेन्द्र तां भवान् दृष्टुमर्हति। यानि रत्नानि मणयो गजास्वादीनि वेदो त्रिलोके तु समस्तानि साम्प्रतं भ्रान्तिते गृहे। ऐरावता समानीतो गजरत्नं पुरन्दरात् परिजाततरुश्चायं तथैवोचो श्रवाय। विमानं हंसयुक्तं ये तिष्ठन्ति ते गणे रत्नभूतमिहानीतं यदा स्वेद्वत्सोद्धुतं निधिरेश महापद्मं समानीतो धनेश्वरा। किञ्जरागिनीं ददौ चाब्धिर्मालामलपङ्कजं छत्रं ते वारुणं गेया काञ्चनास्त्रातिष्ठति। तथा यां स्यानन्दनो वरो याः पुरासीत् प्रजापते। मृत्युरुत्क्रन्थिता नाम सतीश त्वया ऋता पाशासलिलराजस्य भ्रातुस्तव परिगृहे। निशुम्भस्याब्धिजातश्च समस्तरत्नजातया वह्निरपि ददौ तुभ्यम् अग्निशोचे च वाससि। एवं दैतेन्द्ररत्नानि समस्त्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान् गृह्यते ऋषियो। निशम्येति वचा शुम्भः सतता चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं दिव्यमहासुरम्। इति चेति च वक्तव्या सा गत्वा वचना मम यथा चावेति सम्प्रीत्या ता कार्यं तया लघु। स तत्र गत्वा यत्रास्ते शैलो देशोऽतिशो वने सा देवी तां तथा प्राह सलक्षणं मधुरया गिरा। दूतुवाच देवी देतेश्वरा शुम्भस्त्रिलोके परमेश्वरा दूतोऽहं परिशस्तेन त्वदसाकाशमेऽगता अभ्याताज्ञ सर्वासु या सदा देवयोनिषो निर्जिताखिल दैत्यारी सा यदाय शृणुष्व तत्। मम त्रिलोक्यमखिलं मम देवावासनुगः यज्ञभागानां सर्वं नुपश्यनामि पृथक् पृथक्। त्रिलोके वररत्नानि मम वास्यानि शेषतः तथैव गजरत्नं च हृत्वा देवीन्द्रवाहनम्। क्षीरोदमत्तनोद्भूतम् अश्वरत्नममामरेव चैव सर्वसंसंज्ञां तत्प्रणिपात्या समर्पितम्। यानि चान्यानि देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तन्मयैव शोभने। स्त्रीरत्नभूतां त्वां देवी लोके मन्मया वयम्। सा त्वस्मान् पाक च यतो रत्नभुजे वयम्।
मा वा मानवजं वापि निशुम्भमुरविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूता शिवेयता परमेश्वर्यमतुलं प्राप्तससे मत्परिग्रहात् एतद्बुद्धः समालोच्य मत्परिग्रहतां प्रजारिषुवच एत्युक्त्वा सा तदा देवी गम्भीरान्ता स्मृता जगो दुर्गा भगवती भद्रा एदं धार्यते जगदेव्योवाच सत्यमुक्तं त्वया तत्र मिथ्या किञ्चित् योदितं त्रैलोक्याधिपते शुम्भ निशुम्भ च वितादृशा किं त्वत्र यत् प्रतिज्ञान्तं मिथ्या तद्यते कथं श्रूयताम् अल्पबुद्धित्वा प्रतिज्ञाया कृता यो मां जयति संग्रामे यो मे दर्पं विपोहति यो मे प्रतिफलो लोके समे वृद्धा भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वामासुरा मा जित्वा किं चरेणात्र पाणिं गृह्णन्तु मे लघुदूतवाच अवलिप्ता सेवं त्वं देवी ब्रूहि ममाकृता दुर्लोके का ममातिष्ठेर्दग्रे शुम्भनिशुम्भयो अन्येषामपि दैत्यानां सर्वे देवा नवे युधे तिष्ठन्ते सम्मुखे देहि किं पुनः स्त्रीत्वमेका इन्द्रध्यासकला देवस्तत्रयोर्तेषां संयुगे शुम्भादीनां कलां तेषां स्त्रीप्रयासस्य सन्मुखम् सा त्वं गच्छ मयि भोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षणनिर्धूत घोरहा मां गमिष्यसि देवोवाच एवमेतद्बलिं शुम्भो निशुम्भो चातिवीर्यवान् किं करोमि प्रतिज्ञामि यदा नालोचिता पुरा सा त्वं गच्छ मय्युक्तं ते एतत् सर्वमादृता तदाक्ष्वा सुरेन्द्राय सचयुक्तं करोतु तत् मार्कण्डेयपुराणे शावर्णिके वनवन्तरे देवी माहात्म्ये देव्या दूतसंवादो नाम पंचमोऽध्याय मां दुर्गा चरणारविन्दम् अर्पयामि पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते।